तरलमधुगृद्बृन्दे बृन्दावने तमनोहरे पशुपशिशुभिः साकं वत्सानुपालनलोलुपः हलधरसखो देव श्रीमन्विचेरितधारयन् गवलमुरळीवेत्रं नेत्राभिराम धनुद्युतिः विहितजगति रक्षं लक्ष्मीकराम्बुजलालितं ददति चरणद्वन्द्वं बृन्दावने त्वयि पावने किमिव न बभौ सम्पत्सम्पूरितं तरुवल्लरी सलिल धरणीगोत्र क्षेत्रादिकं कमलापते विलसदुलपे कान्तारान्ते समीरणशीतले विपुलयमुनातीरे गोवर्धनाचलमूर्धसु ललितमुरलीनादः सञ्चारयन् खलु वात्सकं क्वचन दिवसे दैत्यं वत्साकृतिं त्वमुदैक्षताः रभसविलसत्पुच्छं विच्चायतोऽस्य विलोकयन् किमपि वलिदस्कन्धं रन्ध्रप्रदीक्षमुदीक्षितं तमतचरणे बिभ्रत् विभ्रामयन् मुहुरुच्चकैः कुहचन महावृक्षे चिक्षेपित क्षतजीवितं निपतति महादैत्ये जात्या दुरात्मनि तत्क्षणं निपतनजवक्षुण्ण चोणीरुह क्षतकानने दिवि बृन्दारकः कुसुमोत्करैः शिरसि भवतो हर्षाद् वर्षन्ति नाम तदा हरे सुरभिलतमामूर्धन् ऊर्ध्वं कुतः कुसुमावली निपतति तवेत्युक्तः बालैः सहेलमुदैरयः झटिति धनुजक्षेपेणोध्वं गतस्तरुमण्डलात् कुसुमनिगरः सोऽयं नूनं समेति शनैरिति क्वचन दिवसे भूयस्तरे परुषातपे तपनतनया पातः पातुं गता भवदादयः चलितगरुतं प्रेक्षेमासूर्बकं खलु विस्मृतं क्षितिधरगरुच्छेदे कैलासशैलमिवापरं पिबति सलिलं गोपव्राते भवन्तमभिद्रुतः सखिलनिखिलन् अग्निप्रज्ञं पुनद्रुतमुद्वमन् दलयितुमगात्रोट्यः कोट्या तदासु भवान् विभो खलजनभिदा सञ्चु प्रगृह्य दधारतं सबदि सहजां सन्द्रष्टुं वा मृतां खलु पूतनाम् अनुजमगमभ्यग्रे गत्वा प्रतीक्षितुमेव वा शमननिलयं याते तस्मिन् बखे सुमनो गणे किरति सुमनो वृन्दं बृन्दावनात् गृहमय्यताः ललितमुरलीनादं दूरान्निशम्यवधूजनैः त्वरितमुपगम्याराद आरूढमोदमुदीक्षितः जनितजननी नन्दानन्दः समीरणमन्दिर प्रतिदवसदे शौरे दूरीकुरुष्व ममामयान् सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द।